ഓം ശ്രീ ഗുരുഭ്യോ നമഃ. ഓം നമോ നാരായണായ. ഓം നമോ ഭഗവതേ വാസുദേവായ. ഓം കവികുലഗുരുഃ കാളിദാസഃ. കാളിദാസഃ കവികുലഗുരുഃ ഭവതി. കാളിദാസഃ സംസ്കൃതസാഹിत्ये सः जाज्वल्यमानं नक्षत्रं भवति. लोकसाहित्ये विशिष्टानां कवीन्द्राणां मध्ये कालिदासः उन्नतपदवीम् अलङ्करोति. उक्तं च पुरा कवीनां गणना प्रसङ्गे कनिष्ठिकाधिष्ठित कालिदास अद्यापि तत्तुल्यकवेरभावात् अनामिका सार्थवती बभूव इति. कालिदासस्य अनन्तरगामिनः प्रायेण सर्वे प्रसिद्धाः कवयः कालिदासमहिमानं स्तुवन्त्येव. कुमारिलभट्टः, गोवर्धनाचार्यः, जयदेवप्रभृतयः कवयः निरूपकाश्च कालिदासकृतीनां वैशिष्ट्यम् अङ्गीकुर्वन्तः आसन्. कालिदासस्य अलङ्कारप्रयोगचातुर्यम् अद्भुतावहमेव, विशेषेण तु उपमालङ्कारे. उपमालङ्कारस्य औचित्यं स्वारस्यं च वीक्ष्य उपमा कालिदासस्य, दीपशिखा कालिदासः इत्याद्या सूक्तयः प्रचारे सन्ति. न केवलं भारतीयाः किन्तु पाश्चात्यपण्डिताः अपि कालिदासं विश्वकवित्वेन अङ्गीकुर्वन्ति. सर मोनिया विलियम्स् तम् इण्डियन् शेक्स्पियर् इति नाम्ना व्याहरत्. सर विलियम् जोन्सनः शाकुन्तलस्य भाषान्तरीकरणं वाचयित्वा जर्मन् कविः गथे कालिदासं मुक्तकण्ठं प्रशंसति. विश्वविख्यातस्य कालिदासस्य जीवितकालं विद्यार्जनादिकार्याणि इदानीमपि विवादत्वेन वर्तन्ते. तथापि क्रिस्तोः पूर्वं प्रथमे शतके जन्मलेभे इति केचन अभिप्रयन्ति. ओम श्री गुरुभ्यो नमः. ओम नमो नारायणाय. ओम नमो भगवते वासुदेवाय. ओम सर्वेषां स्वस्तिर्भवतु, सर्वेषां शान्तिर्भवतु, सर्वेषां पूर्णं भवतु, सर्वेषां मङ्गलं भवतु. ओम शान्ति शान्ति शान्तिः. अक्षरं यल्परिभ्रष्टं मात्राहीनं जये भवेत् तत्सर्वं क्षम्यतां देव. रक्ष रक्ष जनार्दन. Please subscribe to my channel. Press the bell icon for notifications. And please share my channel videos. Thank you very much.